ऋषुरुवाच इत्याकर्णवचो देव्या साधुतुमर्षपूरितः समाचष्टसमागम्य दैत्यराजाय विस्तरात् तस्य दूतस्य तद्वाक्य माकर्णासुरराट्ततः सक्रुधप्राह दैत्यानामधीपं धूम्रलोचनं हे धूम्रलोचनांसुत्यं ससैन्ये परिवारितः तामानयबलाद्दुष्टं केशाकर्षणविहलं तत्परित्राणदः कश्चित् यदीवोत्तिष्ठते परः स हन्तव्यो वापि जक्षु गन्धर्व एव वा। ऋषुरुवाच तेनाज्ञप्त्यस्ततः शीघ्रं स दैत्यो धूम्रलोचनः वृतस्सष्टासहस्राणामसुराणां द्रुतं जजौ स दृष्ट्वा तां ततो देवीं तुहिनाचलसंस्थितां जगादोच्चै प्रजाहीति मूलं शुम्भनिशुम्भयो न चेत्प्रीत्याद्य भवति मद्भर्त्यारमुपैष्यति ततो बलन्नयामि स केशाकर्षणविहलं। देव्युवाच दैत्ये शरणे प्रहितो बलवान् बलसंवृतः बलान्न योषि मामेवं ततः किं ते करोम्यहम्। ऋषुरुवाच इत्युक्तसभ्यधावत्या मसूरो धूम्रलोचन हुङ्कारेणैव तं भस्म स चकाराम्बिका ततः अतः क्रुद्धं महासैन्यं मसूराणां तथाम्बिकां बवर्ष सायकैस्तीक्ष्णैः तथाशक्ति परश्वधैः ततो धूतशठः कूपात् कृत्वा नादं शुभैरवं पपातासुरसेनायां सिंहो देव्या सवाहनः कांश्चित्करप्रहारेण दैत्यानाशेन चापरान् आक्रान्ता चाधरन्नन्या जघान सुमहासुरान् केषाञ्चित् पाटयामास नखैकोष्ठानि केसरी तथा तलप्रहारेण शिरांसि कृतवान् पृथक् विच्छिन्नबाहुशिरसः कृतास्तेन तथा परे पपौ च रुधिरङ्कुष्ठा दन्नेषां धृतकेसरः शनेन तद्बलं सर्वं स्वयं नीतं महात्मना तेन केसरिणा देव्या वाहनेनातिकोपिना श्रुत्वा तमसुरं देव्या निहतं धूम्रलोचनं बलं च सहितं कृष्णं देवी केसरिणा ततः चुकोप दैत्याधिपोति शुम्भप्रस्फुरिताधर आज्ञापयामास च तौ चण्डमुण्डौ महासुरौ हे चण्ड हे मुण्डबलैर्बहुलैर्परिवारितौ तत्र गच्छत गत्वा च सा समान्यतां लघु केशस्सा कृच्छबद्धा वा यदीव संशयो युधि तदा शेषा युधैः सर्वैः रसूरैर्विनिहन्यतां तस्यां हतायां दुष्टायां सिंहे च विनिपातिते शीघ्रमागम्यतां बद्धा गृहीत्वा तामथाम्बिकाम्। इति मार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये शुम्भनिशुम्भसेनानी धूम्रलोचनवध षष्ठोऽध्यायः समाप्तम्। ॐ सर्वमङ्गलमङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तुते। ॐ श्री श्री चण्डिके देवी भक्तानां मङ्गलं कुरु।